सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा। दशकं 32। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽत्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखात्रुदेषु वेदेष्वदिश्च किल मत्स्यरूपम् सत्यव्रतस्य त्रमिलादिबर्दोर्नदीजले दर्पयतस्तदानीं कराञ्चलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यता कश्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोबे कलशीं च कूपं वापीं सरसान्निशिषे विभो त्वं योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना भयोतिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेदि वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीत्रः सप्तर्षिभिः सार्धमपारवारिन् उत्कूर्णमानशरणं ययौ त्वां धरान्त्वदादे शकरीमवाप्तां नौरूपिणीमारुहुस्तदादे तत्कम्भगं प्रेषु च तेषु भूयस्त्वमम्बुधेराविरभूर्महीयान्। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। जय मत्स्यावतारिकी जय। जशाकृतिं योजनलक्षदीर्घां ददानमुच्चैस्तरतेजसं त्वां निरीक्ष्य दुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं पबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यं मनुमाददानः क्रोधात्तयग्रीवमभिरुतो भूः स्वतुङ्गशृङ्गशतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे तदानः प्रपञ्चनाकारपते प्रभायाः। हरि ओम्।